नमस्ते। वयं प्रयागराज कुंभमेलायां स्मः। महाकुंभमेलायां त्रिवेणी संगमस्थाने स्मः। अत्र बोट् क्लब् इति स्थाने स्मः। इदानीं नौकाद्वारा त्रिवेणी संगमस्थानं प्रति गन्तुं प्रतीक्षां कुर्वः। इतः स्वल्पं दूरं गन्तव्यं भवति। तत्र त्रिवेणी संगमः भवति। अत्यपूर्वसन्दर्भः अयं, यतोहि ह्यः मौनी अमावास्या सुदिने 10 कोटि जनाः अत्र सम्मिलिताः। सौभाग्यमिदम् अत्यपूर्वः सन्दर्भः इति कारणेन ये अत्र आगन्तुं शक्नुवन्ति भवन्तः सर्वेपि अत्र समागच्छन्तु, कुम्भमेलायां भागं गृह्णन्तु इति प्रार्थना। 44 वर्षानन्तरं प्राप्यते इदं सौभाग्यम्। अस्मिन् जन्मनि अप्राप्यमस्ति। अत एव शक्नुमः चेत् वयमत्र आगच्छामः। यदा शक्तिः भवति, यदा उत्तमकालः आरोग्यं भवेत्, तादृशसन्दर्भे एतादृशम् आगन्तुम् अस्माकं सौभाग्यम् इति कारणेन ये शक्नुवन्ति भवन्तः सर्वेपि कृपया येन केनापि प्रकारेण अत्र आगच्छन्तु। अत्र सर्वविधव्यवस्थाः अपि सन्ति। अस्माकं चिन्तनानुसारं न, अत्र सर्वाः व्यवस्थाः कल्पिताः सन्ति। सम्मर्दः भवत्येव, यतोहि महाकुम्भमेला इति कारणेन। तथापि यत्र कुत्रापि चेदपि भोजनम् अथवा वासव्यवस्था एतत् सर्वमपि सुलभमस्ति। कृपया आगच्छन्तु भवन्तः सर्वेपि। अत्र तु महाकुम्भमेलायां फेब्रुवरी 26 दिनाङ्कपर्यन्तं शिवरात्रिपर्यन्तमस्ति। इतोपि समयः अस्ति। एतत् सौभाग्यम् अस्माकं जीवने प्राप्तमिदम्। अतः वयं यावत् शक्यम् अत्र आगन्तुं प्रयत्नं कुर्मः। हर हर महादेव। भवतां कृतेपि सर्वेषां कृतेपि वयम् अत्र प्रार्थनां कुर्मः। सर्वेषां कृते वयं प्रार्थनां कुर्मः। त्रिवेणी संगम स्नानार्थं गमनम् अधुना। हर हर महादेव।